नमो नमः। सुप्रभातं मित्राणि। सरल संस्कृत संभाषणस्य अस्यां कक्षायां भवतां हार्दं स्वागतम्। मित्राणि, अस्माभिः गतदिवसे प्रगतदिवसे बहु किमपि पठितं। लघु लघु वाक्यैः अस्माभिः संस्कृतं सरलरूपेण कथं वक्तुं वयं शक्ष्यामः तद् वयं ज्ञातवन्तः। अद्य वयं ततः किञ्चित् अग्रे चलामः। शुभस्य शीघ्रं कुतो विलम्बः। ह्यः वयं किं किं पठितवन्तः एकवारं स्मरन्ति वा? गतदिवसे वयं किं किं पठितवन्तः तत् एकवारं पुनः स्मरणं कुर्मः। गतदिवसे अस्माभिः सर्वप्रथमं किं पठितं? कथं सम्यक् अस्ति असम्यक् अस्ति। एकवारं दर्शयामि। महोदयः आगच्छति अस्माकं पार्श्वे। महोदयः अस्ति पवन महोदयः। इदानीं भवन्तः पश्यन्तु। नमस्कारः। भवन्तः पश्यन्ति इदानीं केशाः कथं सन्ति? सम्यक् सन्ति। इदानीं किञ्चित् एवं कुर्मः। कथमस्ति? असम्यक् अस्ति। इदानीं सम्यक् अस्ति। कथमस्ति? सम्यक् अस्ति। महोदय, भवतां स्वास्थ्यं कथमस्ति? सम्यक् अस्ति। सम्यक् अस्ति। महोदयस्य स्वास्थ्यं सम्यक् अस्ति। भवतः गृहजनाः कथं सन्ति? गृहजनाः सम्यक् सन्ति। गृहजनाः सम्यक् सन्ति। बहु उत्तमं, धन्यवादः। तर्हि कथम् अस्ति, कथं सन्ति। कथम् अस्ति? भवतः स्वास्थ्यं कथम् अस्ति? भवतः गृहजनाः कथं सन्ति? तर्हि कथम् अस्ति एतद् अस्माभिः ज्ञातम्। अहं बुभुक्षा निवारणार्थं भोजनं करोमि। अहं बुभुक्षा निवारणार्थं भोजनं करोमि। भवान् किमर्थं भोजनं करोति? भवान् भोजनं किमर्थं करोति? भवान् किमर्थं पठति? किमर्थं भवान् अत्र आगच्छति? किमर्थम्? अहं ज्ञानार्थं संस्कृतं पठामि। अहं स्वास्थ्यरक्षणार्थं प्रातः धावामि। स्वास्थ्यरक्षणार्थं प्रातः धावामि। भवान् किमर्थं धावति? किमर्थं पठति? किमर्थं लिखति? किमर्थं गच्छति? किमर्थं इति अस्माभिः ज्ञातम्। इदानीं शीघ्रं मन्दं जनार्दनः आगच्छति। स्पन्दनं च शीघ्रं मन्दं भवान् शीघ्रं चलतु। ठीक, अस्तु। इदानीं स्पन्दनं शीघ्रं चलति। स्पन्दनं शीघ्रं आगच्छति। भवान् मन्दं जनार्दनः मन्दं चलति। कथं चलति? मन्दं चलति। जनार्दनः मन्दं आगच्छति। शीघ्रं मन्दं। धन्यवादः। तर्हि शीघ्रं मन्दं। राकेशः शीघ्रं कार्यं करोति। कथं करोति? शीघ्रं कार्यं करोति। मुकेशः शनैः मन्दं कार्यं करोति। तस्य गतिः का? मन्दं कार्यं करोति। मन्दं वाक्यं वदति। सः शीघ्रं वाक्यं वदति। शीघ्रं मन्दं। ततः अग्रे उच्चैः निच्चैः। इदानीं महोदयः आगच्छति। स्पन्दनमपि आगच्छति। महोदयः एकं गीतं गायति। स्पन्दनम् एकं गीतं गायति। महोदयः उच्चैः गायति। भवान् मन्दं गायति, शनैः गायति। महोदयः एकं गीतं गायति। कृत्वा नवदृढसङ्कल्पं वितरन्तो नवसन्देशम्। बहु उत्तमं। महोदयेन उच्चैः गीतं। कथं गीतम्? उच्चैः। महोदयः उच्चैः गीतं गायति। भवान् एकं गीतं गायति। उत्तमं। स्पन्दनं मन्दं शनैः गायति। पवन महोदयः उच्चैः
इति। धन्यवादः। तर्हि उच्चैः शनैः, उच्चैः निच्चैः, उच्चैः शनैः च। सो एतत् अस्माभिः गतदिवसे पठितम्। सो अहं गच्छामि, अहं गच्छामि, अहं भोजनालयं गच्छामि, तत्र रोटिकां खादामि, ओदनम् अपि खादामि। रोटिकां खादामि, ओदनम् अपि खादामि। अहं संस्कृतं जानामि, अहं हिन्दीम् अपि जानामि। संस्कृतं जानामि, हिन्दीम् अपि जानामि। सो स्पन्दनम् अत्र आगच्छति। अहं स्पन्दनम् आह्वयामि, अहं कुलभूषणः, अहं कुलभूषणम् अपि आह्वयामि। स्पन्दनम् आह्वयामि, कुलभूषणम् अपि आह्वयामि। सो धन्यवादः। अपि, सो स्पन्दनम् आह्वयामि, कुलभूषणम् अपि आह्वयामि। संस्कृतं जानामि, हिन्दीम् अपि जानामि। अहं लिखामि, पठामि अपि। अहं लिखामि, अहं पठामि अपि। सो एतत् अस्माभिः गतदिवसे पठितम्। इदानीं प्रश्नाः पुनः अस्माभिः किं पठितं? सप्तककाराः पठिताः। किं किं? किं, कुत्र, कति, कदा, कुतः, कथं, किमर्थं। सप्त प्रश्नाः सन्ति। तेषु प्रश्नेषु अहम् उत्तरं वदिष्यामि। स्पन्दनम् आगच्छति। अहम् उत्तरं वदामि, भवान् प्रश्नं करोति। किमिति? सो मम नाम दीपचन्द्रः। भवतः नाम किं? किम्? अस्तु। तत् श्वेतफलकं। तत् किं? तत् किम्? अस्तु। एषा घटी। एषा किं? ऐसा किम्? अस्तु, धन्यवादः। तर्हि एवं प्रकारेण तत् किम्? अस्तु, भवतः नाम किम्? भवतः ग्रामस्य नाम किम्? अस्तु, उत्तरप्रदेशस्य राजधान्याः नाम लखनऊ। तर्हि उत्तरप्रदेशस्य राजधान्याः नाम किम्? तर्हि एवं प्रकारेण कुत्र? मम ग्रामः सोमेश्वरे अस्ति। तर्हि प्रश्नः कः? भवतः ग्रामः कुत्र अस्ति? वृक्षः तत्र अस्ति। तर्हि वृक्षः कुत्र अस्ति? एवं प्रकारेण भवन्तः प्रश्नं कर्तुं शक्नुवन्ति। तथैव कति? मम पार्श्वे 10 लेखन्यः सन्ति। तर्हि प्रश्नः किं भविष्यति? भवतः पार्श्वे कति लेखन्यः सन्ति? मम परिवारे 10 जनाः सन्ति। तर्हि भवतः परिवारे कति जनाः सन्ति? सो मम राज्ये उत्तराखण्ड राज्ये 13 जनपदाः सन्ति। तर्हि प्रश्नः किं भविष्यति? उत्तराखण्ड राज्ये कति जनपदाः सन्ति? सो कति? पुनः कदा? अहं 5 वादने उत्तिष्ठामि। प्रश्नः किं? भवान् कदा उत्तिष्ठति? तो पुनः मम भ्राता 10 वादने कार्यालयं गच्छति। तर्हि प्रश्नः भवतः भ्राता कदा कार्यालयं गच्छति? तो कुतः? कुतः? अहं इतः गृहं गच्छामि। भवान् कुतः गृहं गच्छति? अहं इतः गृहं गच्छामि। सो पुनः कथम् अस्ति? भवतः स्वास्थ्यं कथम् अस्ति? मम स्वास्थ्यं सम्यक् अस्ति। भवतः लेखनी कथम् अस्ति? मम लेखनी सम्यक् अस्ति। भवतः लेखः कथम् अस्ति? मम लेखः उत्तमम् अस्ति। तो किमर्थम्? अहं बुभुक्षा निवारणार्थं भोजनं करोमि। भवान् किमर्थं भोजनं करोति? तो एवमेव भवन्तः तत्र प्रश्नाः लिखित्वा स्थापयन्तु। अस्तु, किं? भवतः नाम किं? भवान् कुत्र वसति? भवतः कति भ्रातरः सन्ति? पुनः भवान् कदा उत्तिष्ठति? भवान् कुतः अत्र आगच्छति? भवतः स्वास्थ्यं कथमस्ति? भवान् किमर्थं संस्कृतं पठति? एवं प्रकारेण 7 प्रश्नाः कृपया लिखन्तु। तेन अभ्यासः अधिकाधिकः भविष्यति। अस्तु, तर्हि किं, कुत्र, कति, कदा, कुतः, कथं, किमर्थं? किं अभवत्? किं, कुत्र, कति, कदा, कुतः, कथं, किमर्थं? सो इदानीं स्पन्दनम् आगच्छति। अहम् आज्ञां ददामि, भवान् अस्तु इति वदति। अस्तु करोमि, अस्तु पठामि। अस्तु, कृपया पठतु। अस्तु पठामि। उच्चैः अस्तु पठामि। स्वीकारोक्तिः यत्र भवति तत्र अस्तु इति शब्दस्य प्रयोगः। कृपया गच्छतु। अस्तु गच्छामि। कृपया अत्र आगच्छतु।
अस्तु करोमि, अस्तु अहं गच्छामि, अस्तु अहं पाठं पाठयामि, अस्तु अहं जलम् आनयामि, अस्तु कृपया जलम् आनयतु, अस्तु आनयामि, कृपया संस्कृतं पठतु, अस्तु अहं पठामि, कृपया तत्र गच्छतु, अस्तु अहं गच्छामि। एवं प्रकारेण अस्तु इति स्वीकारोक्तिः। सम्यक्। तर्हि अग्रे चलामः। भवतः नाम किम्? भवतः नाम किम्? अहं न जानामि, अहं न जानामि। जनार्दनः अत्र आगच्छति। आम्, भवतः गृहं कुत्र अस्ति? मम गृहं मणिपुरे अस्ति, परन्तु इदानीम् अहं ज्ञातवान्, इतः पूर्वं भवतः गृहं कुत्र अस्ति अहं न जानामि। इदानीं ज्ञातवान् भवतः गृहं कुत्र अस्ति। भवतः पिता इदानीं कुत्र अस्ति अहं न जानामि। किं कुत्र, किं कुत्र कति कदा कुतः कथं किमर्थम् इति सप्तप्रश्नानां भवन्तः अत्र प्रयोगं कर्तुं शक्नुवन्ति। कथम् इति भवतः नाम किम् अहं न जानामि। सो भवतः गृहं कुत्र अस्ति इति अहं न जानामि। भवतः गृहे कति जनाः सन्ति इति अहं न जानामि। सो पुनः किं कुत्र कति। अस्तु, भवान् कदा कार्यालयं गच्छति इति अहं न जानामि। सो किं कुत्र कति कदा कथं कुतः इत्युक्ते भवान् कुतः वस्त्रं क्रीणाति अहं न जानामि। तर्हि किं कुत्र कति कदा कुतः कथं किमर्थम् इति सप्तप्रश्नानां भवन्तः अहं न जानामि अत्र योजितुं शक्नुवन्ति। सो अहं न जानामि। इदानीं स्पन्दनम् आगच्छति। स्पन्दनम् अस्ति, स्पन्दनं गच्छति, स्पन्दनं गच्छति, स्पन्दनं गतवान्, स्पन्दनं गतवान्, गच्छति गतवान्। इदानीं स्पन्दनं गतवान् वा? आम्, आगच्छति। स्पन्दनम् आगच्छति, स्पन्दनम् आगतवान्, स्पन्दनम् आगतवान्, गतवान् आगतवान्। अस्तु, किमपि पठति वा? एकवारं क्रियापदानाम् अभ्यासं करोति। क्रीडति, नयति, भवति, खादति, करोति। पर्याप्तं, पर्याप्तम्। आम्, इदानीं पठति, पठितवान्, स्पन्दनं क्रियापदानि पठितवान्। अस्तु, पठति पठितवान्। धन्यवादः। तर्हि गच्छति गतवान्, भूतकालिकं प्रयोगं। भूतकालिकः प्रयोगः किमस्ति? गच्छति गतवान्, पठति पठितवान्, लिखति लिखितवान्, हसति हसितवान्, करोति कृतवान्। सो भवतां पार्श्वे तत्र क्रियापदानाम् एकं कोष्टकम् अस्ति, पत्रम् अस्ति। कृपया तत्र पश्यन्तु। अहम् एकवचनम् अहं वर्तमानकालिकं वदामि, भवन्तः तस्य किं वदिष्यन्ति? भूतकालिकं वदिष्यन्ति। अस्तु, क्रीडति क्रीडितवान्, नयति नीतवान्, अस्तु, खादति खादितवान्। एवं प्रकारेण स्पन्दनम् आगच्छति, वयम् अभ्यासं कुर्मः। अस्तु, गच्छति गतवान्, गच्छति गतवान्, आगच्छति आगतवान्, आगतवान्, क्रीडति क्रीडितवान्, क्रीडितवान्, नयति नीतवान्, नीतवान्, भवतु, खादति खादितवान्, खादितवान्, करोति कृतवान्, भवतु, शृणोति श्रुतवान्, प्रेषयति प्रेषयितवान्, जानाति जानितवान्, ज्ञातवान्, भवतु, ददाति दत्तवान्, दत्तवान्, ददाति दत्तवान्, स्मरति स्मरितवान्, स्मृतवान्, सूचयति सूचितवान्, सूचितवान्। भवतु, तर्हि सूचितं सूचयति एकवचने किं नाम? वर्तमानकालिके भूतकालिके सूचितवान्, पठितवान्, गतवान्, आगतवान्। अस्तु, एवमेव प्रकारेण प्रयोगं कर्तुं शक्नुवन्ति। सः कार्यं कृतवान्, सः कार्यं करोति, सः कार्यं कृतवान्, सः पाठं पठति, सः पाठं पठितवान्, सः लेखं लिखति, सः लेखं लिखितवान्। सो एवमेव प्रयोगं कर्तुं शक्नुवन्ति। स्पन्दनं पुनः आगच्छति। भवान्
वर्तमानकालिकं रूपं वदतु सः गच्छति अस्तु वा एवं छात्रः कार्यं करोति अहं तस्य भूतकालिकं प्रयोगं करोमि अस्तु आं प्रारभ्यताम् सः हसति सः हसति सः हसितवान् बालकः गच्छति बालकः गतवान् सः क्रीडति सः क्रीडितवान् सा प्रेषति सा प्रेषयति सा प्रेषितवती सम्यक् तर्हि सः गतवान् सः पठितवान् छात्रः लिखितवान् एवमेव भवन्तः प्रयोगं कर्तुं शक्नुवन्ति भूतकालिकं सः कार्यं कृतवान् सः लेखं लिखितवान् सम्यक् इदानीं यदि स्त्रीलिङ्गे भवति एतत् तु अस्ति पुल्लिङ्गं सः कार्यं कृतवान् पुल्लिङ्गे सा इति अस्ति स्त्रीलिङ्गे महिला कार्यं कृतवती कृतवान् इत्यस्य स्थाने कृतवती महिला कार्यं कृतवती बालिका पाठं पठितवती बालिका पाठं पठितवती सा हसितवती सः हसितवान् सा हसितवती सो एवमेव भवन्तः प्रयोगं कर्तुं शक्नुवन्ति भूतकालिकः प्रयोगः कथं सः कार्यं कृतवान् सा कार्यं कृतवती बालकः पाठं पठितवान् बालिका पाठं पठितवती तो हम एक बार पुनः आगच्छति महोदयः आम् अस्तु महोदयः महोदय अहं वदिष्यामि पुल्लिङ्गे सः कार्यं कृतवान् भवान् वदिष्यति सा कार्यं कृतवती अहं वदिष्यामि छात्रः कार्यं कृतवान् भवान् वदिष्यति छात्रा कार्यं कृतवती सो छात्रः कार्यं कृतवान् छात्रः कार्यं कृतवती छात्रा कार्यं कृतवती बालकः लेखं लिखितवान् बालकः लेखं लिखितवती बालिका लेखं लिखितवती धन्यवादः तर्हि बालकः लेखं लिखितवान् बालिका लेखं लिखितवती छात्रः लेखं लिखितवान् छात्रा लेखं लिखितवती तर्हि एवमेव भवन्तः पुल्लिङ्गे स्त्रीलिङ्गे च तस्य प्रयोगं कर्तुं शक्नुवन्ति सो तर्हि गतवान् गतवती पठितवान् पठितवती आगतवान् आगतवती सो अहं पुल्लिङ्गं वदामि भवान् तस्य स्त्रीलिङ्गं करोतु सो गतवान् गतवती पठितवान् पठितवती नीतवान् नीतवती सो खादितवान् खादितवती कृतवान् कृतवती श्रुतवान् श्रुतवती प्रेषितवान् प्रेषितवती दत्तवान् दत्तवती स्मृतवान् स्मृतवती सूचितवान् सूचितवती इष्टवान् इष्टवती स्थापितवान् स्थापितवती रुदितवान् रुदितवती आहूतवान् आहूतवती सः बालकम् आहूतवान् सा बालकम् आहूतवती सम्यक् तर्हि गतवान् गतवती पठितवान् पठितवती हसितवान् हसितवती एवमेव प्रकारेण प्रयोगं कर्तुं शक्नुवन्ति गतवान् गतवती पठितवान् पठितवती कलिका अस्ति किमस्ति कलिका अस्ति पुष्पं भविष्यति कलिका अस्ति पुष्पं भविष्यति तो जनार्दनः आगच्छति बालकः अस्ति युवकः भविष्यति बालकः अस्ति इदानीं युवकः भविष्यति धन्यवादः पठति पठिष्यति लिखति लेखिष्यति हसति हसिष्यति गच्छति गमिष्यति क्रीडति क्रीडिष्यति खेलति खेलिष्यति भविष्यत्काले हम सः कार्यं करिष्यति सः गृहं गच्छति सः गृहं गमिष्यति हम नेक्स्ट आगच्छति पुनः अभ्यासं कुर्मः भविष्यत्कालिकं रूपाणाम् अहं वदिष्यामि गच्छति भवान् वदिष्यति गमिष्यति सो तस्य भविष्यत्कालिकं रूपम् उच्चैः सो गच्छति गमिष्यति आगच्छति आगमिष्यति क्रीडति क्रीडिष्यति अस्तु भवति भविष्यति खादति खादिष्यति करोति करिष्यति उत्तमं शृणोति
श्रोष्यति उत्तमं जानाति ज्ञास्याति जानाति ज्ञास्यति प्रेषयति प्रेषयिष्यति बहु उत्तमं ददाति दास्यति सम्यक् तर्हि एवमेव भवतां पार्श्वे क्रियापदानां तत् रूपाणि सन्ति तान् वयं प्रयोगं कर्तुं शक्नुमः ददाति दास्यति करोति करिष्यति जानाति ज्ञास्यति क्रीडति क्रीडिष्यति प्रयोगं कुर्मः बालकः अस्ति युवकः भविष्यति युवकः भविष्यति सः कार्यम् इदानीं करोति सः कार्यं करिष्यति सः कार्यं करिष्यति भविष्यत्काले सः पाठं पठिष्यति सः लेखं लेखिष्यति स्पन्दनम् आगच्छति अहम् एकवचनं रूपं वर्तमानकालिकं रूपं वदामि भवान् भविष्यत्कालिकं रूपं वदिष्यति सः कार्यं करोति सः कार्यं करिष्यति सः पाठं पठति सः पाठं पठिष्यति छात्रः पाठं पठति छात्रः पाठं पठिष्यति बालकः क्रीडाक्षेत्रं गच्छति बालकः क्रीडाक्षेत्रं गमिष्यति सम्यक् तर्हि गच्छति गमिष्यति पठति पठिष्यति आनयति आनेष्यति नयति नेष्यति सम्यक् यथा सः स्नानफेनकं नयति कोऽपि अस्ति सः स्नानफेनकं नयति सः स्नानफेनकं नेष्यति सः नेष्यति अहं पाठं पठामि अहं पत्रं पठामि अहं श्वः पत्रं पठिष्यामि अहं पठिष्यामि सः पठिष्यति अहं पठिष्यामि अहं कार्यं करिष्यामि अहं गृहं गमिष्यामि अहं गृहं गमिष्यामि अहं क्रीडाक्षेत्रं गमिष्यामि अहं भोजनं करिष्यामि अहं भोजनं करोमि अहं भोजनं करिष्यामि अहं पाठं पठामि अहं पाठं पठिष्यामि इदानीं नेक्स्ट् आगच्छति अहम् एकवचनं वदामि वर्तमानकालिकं भवान् तस्य भविष्यत्कालिकं करिष्यति यथा अहं वदिष्यामि अहं पाठं पठामि भवान् वदिष्यति अहं पाठं पठिष्यामि अहं पाठं पठामि पठिष्यामि भविष्यत्कालिकं तर्हि अहं कार्यं करोमि अहं कार्यं करिष्यामि अहं भवामि भविष्यामि अहं IAS ऑफिसर भविष्यामि भवामि अहं IAS ऑफिसर भविष्यामि मम शुभाशयः भवतां कृते भवान् IAS ऑफिसर भवतु तर्हि एवमेव प्रकारेण भवामि भविष्यामि पठामि पठिष्यामि लिखामि लेखिष्यामि तर्हि एतत् एव अस्ति वर्तमानकालिकरूपातः भविष्यत्कालरूपपर्यन्तं पठामि पठिष्यामि लिखामि लेखिष्यामि हसामि हसिष्यामि करोमि करिष्यामि भवन्तः अपि किञ्चित् वाक्यानां तत्र अभ्यासं कुर्वन्तु कमेंट बॉक्स मध्ये गत्वा कृपया ये केऽपि पश्यन्ति ते इदानीमपि अनन्तरमपि स्वपुस्तिकायां वा तत्र वा लिखन्तु तेन अभ्यासः भविष्यति तत् कुर्वन्तु कृपया तर्हि पठामि पठिष्यामि इदानीं अहम् आह्वयामि आवाहनं करोमि अहं स्पन्दनं कुलभूषणं रेक्सं जनार्दनं च आगच्छन्ति च अहं स्पन्दनम् आह्वयामि रेक्सम् आह्वयामि कुलभूषणम् आह्वयामि जनार्दनम् आह्वयामि अहं स्पन्दनं रेक्सं कुलभूषणं जनार्दनं च आह्वयामि धन्यवादः च अहं भोजनं करोमि भवन्तः अपि भोजनं कुर्वन्ति अहं भोजने रोटिकां शाकम् ओदनं च खादामि अहं रोटिकां खादामि अहं शाकं खादामि अहं ओदनं खादामि अहं भोजने शाकं रोटिकाम् ओदनं च खादामि अहं पठामि अहं संस्कृतं हिन्दीं गणितं पठामि अहं
संस्कृतं हिंदीं गणितं च पठामि च सो अहं मम गृहे माता पिता पत्नी पुत्रः च सन्ति मम गृहे माता पिता पुत्रः पत्नी च सन्ति सो मम जनपदे कति तहसीलाः सन्ति 28 तहसीलाः सन्ति च इदानीं प्रयोगं करिष्यन्ति भवन्तः च कथम् अहं स्वीकरोमि कथम् अहं स्नानफेनकं वस्त्रफेनकं कङ्कणं च स्वीकरोमि अहं स्नानफेनकं वस्त्रफेनकं कङ्कणं च स्वीकरोमि च सो अहं रामः कृष्णः मोहनः च लिखामि त्रयाणां नामानि लिखामि मोहनः रामः मुकेशः च लिखामि च भवन्तः किं किं कुर्वन्ति च अहं भोजने तक्रं दुग्धं चायं च पिबामि भोजनान्ते तक्रं दुग्धं चायं च पिबामि च इति प्रयोगं स्पन्दनम् आगच्छति भवान् च किं किं करोति भोजने पठने इत्यपि च यथा अहं संस्कृतं गणितं व्याकरणं च पठामि च सूपः ओदनं जलं च खादामि पिबामि च उत्तमं सम्यक् तर्हि एवमेव प्रयोगं व्याख्यानिक्षति भवान् किं किं खादति भोजने ओदनं रोटिकां सूपं शाकं यत्किमपि च इति योजयित्वा अहं भोजनं च सूपम् अपि खादामि च यथा भोजनमस्ति भोजनं भवन्तः कुर्वन्ति सम्यक् भोजने किं किं खादन्ति यथा मध्याह्नभोजने अहम् ओदनं रोटिकां शाकं सूपं च खादामि सो एवं प्रकारेण समये भवन्तः किं किं कार्याणि कुर्वन्ति कानि कार्याणि कुर्वन्ति ततः अन्ते च इति योजयित्वा यथा अहं रामं रमेशं मुकुन्दं च आह्वयामि त्रीन् आह्वयामि अतः रमेशं मुकुन्दं राकेशं च आह्वयामि अहं दूरवाणीं चलवाणीं संगणकं च चालयामि सो एकस्मिन् समये बहूनि कार्याणि यदा कुर्वन्ति च इति प्रयोगः भवति च इति सो बुभुक्षा अस्ति अतः भोजनं करोमि बुभुक्षा अस्ति अतः भोजनं करोमि इदानीं पिपासा अस्ति किमस्ति पिपासा अस्ति अतः जलं पिबामि पिपासा अस्ति अतः जलं पिबामि अतः संस्कृते मम रुचिः अस्ति अतः संस्कृतं पठामि अतः सो पठनम् आवश्यकम् अस्ति अतः संस्कृतं पठामि अतः सो भोजनं सिद्धम् अस्ति अतः भोजनार्थम् आगच्छन्तु अतः सो अतः करोतु अतः गच्छति अतः पठति अतः लिखति सो अतः यथा सः परिश्रमः करोति किमर्थं सफलतां प्राप्तुं सफलताम् इच्छति अतः परिश्रमं करोति सफलताम् इच्छति अतः परिश्रमं करोति सो अतः बीजं वपति अतः सो किं फसल इच्छति अतः बीजं वपति सो एवं प्रकारेण भवन्तः अतः इत्यस्य प्रयोगं कर्तुं शक्नुवन्ति यथा पिपासा अस्ति अतः जलं पिबामि
बुभुक्षा अस्ति अतः भोजनं करोमि, अंधकारः अस्ति अतः दीपं ज्वालयामि, अतः दीपं ज्वालयामि। एवं प्रकारेण अतः इत्यस्य प्रयोगं कर्तुं शक्नुवन्ति। सो स्पन्दनम् आगच्छति। अहं वाक्यद्वयं वदामि, भवान् तत्र अतः इति योजयतु। सो अंधकारः अस्ति दीपं ज्वालयामि, अंधकारः अस्ति अतः दीपं ज्वालयामि। बुभुक्षा अस्ति भोजनं करोमि, बुभुक्षा अस्ति अतः भोजनं करोमि। पिपासा अस्ति जलं पिबामि, पिपासा अस्ति अतः जलं पिबामि। संस्कृते रुचिः अस्ति संस्कृतं पठामि, संस्कृते रुचिः अस्ति अतः संस्कृतं पठामि। कोरोना संकटम् अस्ति अतः सर्वे जनाः गृहे सन्ति। कोरोना संकटम् अस्ति अतः सर्वे जनाः गृहे सन्ति। उत्तमं। तर्हि एवमेव प्रकारेण अतः बुभुक्षा अस्ति अतः भोजनं करोति, कोरोना संकटम् अस्ति अतः सर्वे जनाः गृहे सन्ति। अतः तस्य प्रयोगः। अतः च अतः प्रातःकाले अहम् उत्तिष्ठामि, प्रातःकाले अहं चायं न पिबामि, दुग्धं न पिबामि, अहं प्रातःकाले जलमेव पिबामि, चायं न पिबामि, दुग्धं न पिबामि, जलम् एव पिबामि। मध्याह्नकाले अहं रोटिकां न खादामि, शाकं न खादामि, ओदनम् एव खादामि। मध्याह्नकाले भोजने अहम् ओदनमेव खादामि। सत्यमेव जयते, असत्यं न जयते, सत्यमेव जयते। अहं रात्रिकाले 10 वादने एव शयनं करोमि, एकादश वादने शयनं न करोमि, 9 वादने शयनं न करोमि, 10 वादने एव शयनं करोमि। संस्कृत संभाषण कक्षायाम् अहं संस्कृतम् एव वदामि, हिन्दीं न वदामि, आंग्लं न वदामि, संस्कृतम् एव वदामि। एव इति योजयन्तु अत्र सम्यक् रूपेण। एव अहं जलमेव पिबामि, अहं संस्कृतमेव वदामि, अहम् असत्यं न वदामि, अहं सत्यमेव वदामि इति प्रयोगः। आगच्छति कृपया स्पन्दनम्। एव भवान् किं करोति? अहं जलमेव पिबामि, संस्कृतमेव वदामि। कदा भवान् किं करोति कृपया? एव इति प्रयोगः। ओदनमेव खादामि। अधिकाधिकम् एषः ओदनमेव खादति। इतोपि अहं जलमेव पिबामि। कदा? प्रातःकाले महोदयः जलमेव पिबति, चायादिकं न पिबति। सम्यक्। तर्हि एव सः संस्कृत संभाषण कक्षायां संस्कृतमेव वदति, मणिपुरी लैंग्वेज न वदति, हिंदी न वदति, संस्कृतमेव वदति। एव इति प्रयोगः। अहम् अधिकाधिकं दूरवाणी एव चालयामि, संगणकं न चालयामि, दूरवाण्याम् एव प्रयोगं, दूरवाण्याः एव प्रयोगं करोमि। चषकः अत्रैव स्थापयामि, चषकः इदानीं चषकम् अत्रैव स्थापयामि। अस्तु, नाणकमस्ति, इदानीं कुत्र अस्ति? अत्र अस्ति वा, अत्र अस्ति वा? अस्मिन्नेव हस्ते नाणकम् अस्ति, अस्मिन् नास्ति। अस्मिन्नेव हस्ते नाणकम् अस्ति, अस्मिन् एव इति प्रयोगः। अहं सत्यमेव वदामि, सत्यमेव जयते। सः कार्यमेव कुर्वन् भवति, सः कार्यमेव कुर्वन् भवति, परिश्रमं करोति, कार्यमेव कुर्वन् भवति। तर्हि एव इत्यस्य प्रयोगः भवन्तः कर्तुं शक्नुवन्ति। मम नाम दीपचन्द्रः, मम नाम दीपचन्द्रः, अहं शिक्षकः अस्मि, अहं शिक्षकः अस्मि, अहं गायकोऽस्मि,
अहम छात्रोस्मि, अहम नायकोस्मि, नायकः अस्मि, नायकोस्मि, अहम धावकोस्मि, अहम धावको अस्मि, धावकः अस्मि, धावकोस्मि, छात्रोस्मि, मम नाम राधिका, चिन्तयन्तु, मम नाम राधिका, अहम शिक्षिका अस्मि, अहम शिक्षिका अस्मि, अहम छात्रा अस्मि, अहम लेखिका अस्मि, अहम अध्यापिका अस्मि। एवं प्रकारेण अस्मि, अहम छात्रः अस्मि, अहम छात्रा अस्मि, अहम नायकः अस्मि, अहम धावकः अस्मि। सो स्पन्दनम् आगच्छति। भवान् कः अस्ति? अहं छात्र एव अस्मि। अहं छात्रः एव अस्मि। उत्तमं। भवान् छात्रः एव अस्ति। तर्हि अस्मि, अहम् अस्मि, सः अस्ति, सः छात्रः अस्ति, अहं छात्रः अस्मि, सः लेखकः अस्ति, अहं लेखकः अस्मि, सः नायकः अस्ति, अहं नायकः अस्मि, नायकोऽस्मि, गायकोऽस्मि, अध्यापकोऽस्मि। भवन्तः के के सन्ति लिखन्तु कृपया। ये केऽपि पश्यन्ति अनन्तरमपि ये द्रक्ष्यन्ति ते केऽपि लिखन्तु कृपया। सः कः अस्ति इत्युक्ते अहं लेखकः अस्मि, अहं छात्रः अस्मि, अहम् अभियन्ता अस्मि। सो एवं प्रकारेण भवन्तः तस्य प्रयोगं कर्तुं शक्नुवन्ति। सो अस्मि। इदानीं स्पन्दनम् आगच्छति। बुभुक्षा अस्ति, भोजनं करिष्यति अनन्तरं गत्वा। यदि बुभुक्षा अस्ति तर्हि भोजनं करोतु, यदि बुभुक्षा अस्ति तर्हि भोजनं करोतु। पिपासा अस्ति? अस्ति, पिपासा अस्ति, पिपासा अस्ति। तो पिपासा अस्ति, यदि पिपासा अस्ति तर्हि जलं स्वीकरोतु। स्वागतम्। यदि तर्हि सम्यक् ज्ञातवन्तः। यदि पिपासा अस्ति तर्हि किं करोतु? जलं स्वीकरोतु। यदि पठनस्य इच्छा अस्ति तर्हि ऑनलाइन संस्कृतं पठन्तु, ऑनलाइन संस्कृतं पठन्तु। यदि तर्हि यदि अंधकारः अस्ति तर्हि दीपं ज्वालयतु, यदि अंधकारः अस्ति तर्हि दीपं ज्वालयन्तु, ज्वालयतु। सो यदि इच्छा अस्ति तर्हि संस्कृतं पठतु, यदि तर्हि। सो यदि बुभुक्षा अस्ति तर्हि भोजनं करोतु, यदि बुभुक्षा अस्ति तर्हि भोजनं करोतु। यदि पर्यावरणं स्वच्छम् इच्छन्ति तर्हि वृक्षारोपणं कुर्वन्तु, यदि पर्यावरणं सुरक्षितम् इच्छन्ति तर्हि किं कुर्वन्तु? वृक्षारोपणं कुर्वन्तु। सो यदि स्वस्थाः भवितुम् इच्छन्ति तर्हि प्रतिदिनं व्यायामं कुर्वन्तु, यदि तर्हि। सो यदि तर्हि स्पन्दनम् आगच्छति। यदि तर्हि किं किं कुर्वन्तु? यदि पिपासा अस्ति तर्हि जलं पिबतु, पिबतु। यदि बुभुक्षा अस्ति तर्हि भोजनं करोतु। स्वमनसि एकं नूतनं वाक्यं किमपि। यदि जिज्ञासा अस्ति तर्हि पाठं पठतु। बहुत उत्तमं। यदि जिज्ञासा अस्ति तर्हि पाठं पठतु, यदि तर्हि। सो तर्हि अद्य वयं किं किं पठितवन्तः? गच्छति गतवान्, पठति पठितवान्, लिखति लिखितवान्। तद् भूतकालिकं प्रयोगं। पुनः गच्छति गमिष्यति, पठति पठिष्यति, लिखति लेखिष्यति, हसति हसिष्यति। एतत् भविष्यत्कालिकं प्रयोगं। सो एतत् अस्माभिः पठितं। पुनः अतः यत् बुभुक्षा अस्ति अतः भोजनं करोति, इच्छा अस्ति अतः तत्र भ्रमणार्थं गच्छति। अतः सो सः राकेशं मोहनं मुकुन्दं च आह्वयते च, सः भोजने रोटिकां सूपं कीलाटं च खादति। सो एवं प्रकारेण च इत्यस्य प्रयोगं वयं कृतवन्तः। अग्रे एव सः सत्यमेव वदति,
सः प्रातः काले जलमेव पिबति, सः मध्याह्नकाले शयनं करोति, जागृतमेव भवति। तो एवं प्रकारेण एव यदि तर्हि, यदि अंधकारः अस्ति तर्हि प्रकाशं करोतु, यदि दुर्गन्धः अस्ति तर्हि किं करोतु, धूपबत्तिं करोतु। एवं प्रकारेण यदि तर्हि इत्यस्य प्रयोगं वयं कृतवन्तः। तो अद्यतनपाठम् अत्रैव समापयामः। श्वः पुनः भवतां समक्षे नूतन विषयान् आनीय भवद्भिः सह मेलनं कुर्मः इत्युक्त्वा विरमामि। नमो नमः, धन्यवादः।